अहं रुद्रभिर्वसुश्चराम्यहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणोभाविवर्म्यहमिन्द्राज्ञे अहमद्विभोभा अहं सोममानसंविवर्म्यहं भक्तारब्धभूषणं अहं सदामित्रविणं भविष्मते सुभ्राज्ञे यजमानाय सुन्वते अहं रात्रे संगमने वसूनां चिकितुषे प्रथमा यज्ञानां कामात् एव विदधः पुरत्रा भूरिस्तात्राम् भूया आवेशयन्ते मया सो अन्नमद्य विपश्यति यः प्राणितिय एकेन शृणोत्युक्तम् अमन्तभौमान्त उपक्षयन्ति श्रुतिश्रुतशद्धेवन्ते वदामि अहमेव स्वयमिदं वदामि जुष्टं देवेभिर्तमानुषेभिः यङ्कामयेतन्तमक्लं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम् अहं मित्राय धनरातनोमि ब्रह्मद्विशेषरवेहं तवाहु अहं जनाय समदं कृणोम्यहं द्यावा पृथिवे आविवेश अहं सुवे पितरमस्य मूर्धन्ममयोनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वोतामूं द्यां वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाहम्